එවියන් වැඩමවා යකුන් යක්ෂණයන් බැඳ වැඩගත් මාතර අපරැක්ක වෛද්‍ය රංකොත් ගුරු පරපුරේ නොවරදින බල සම්පන්න අභිරහස් ගුරුකම්. ගුප්ත විද්‍යා විශාරද, ගුප්ත විද්‍යා ගවේෂණ සම්මානලාභී විහාරාධිපති පූජ්‍ය ජුබ්බිලියේ ධම්මසිරි ගුරු හාමුදුරුවෝ ඕනෑම ගුරුකම් කටයුත්තක් සඳහා විශ්වාසයෙන් නමතන්න. ඉමෝ, වයිබර්, වට්සැප් සඳහා 0712 89 83 254. ඔයාගේ ආදරවන්තයා ආදරවන්තිය, එහෙම නැත්නම් ඔයාගේ සැමියා බිරිඳ කලින්ට වඩා වෙනස් වෙලාද? ඔයා ගැන කලින් තරම් සැලකිල්ලක් දක්වන්නේ නෑ වගේද? අනියම් සම්බන්ධයක් ඇති කියලා සැකයිද? එහෙනම් දේවකතා YouTube නාලිකාවෙන් ප්‍රථම වතාවට ඉදිරිපත් කරන මේ කාම දෙවියන්ගේ අතිශය රහසිගත ගුප්ත මන්ත්‍රය ඔයා වෙනුවෙන්මයි. කලින් කිව්ව ප්‍රශ්නවලට නිසක විසඳුම් මේ මන්ත්‍රයෙන් ලබා ගන්න පුළුවන් වගේම මේ මන්ත්‍රය කියනකොට එයා ඔයා වෙතම තබාගෙන ඔයාට විතරක්ම ආකර්ෂණය කරවනවා. ඔයාට කරන්න තියෙන්නේ බොහොම පොඩි දෙයයි. වීඩියෝවේ මේ මන්ත්‍රයේ 108 වතාවක් වාදනය වෙන විදිහට සකස් කළ තියෙන නිසා 108 වාර කරන සම්පූර්ණ වීමට සම්පූර්ණ වීඩියෝම භක්තියෙන් සහ අවධානයෙන් ශ්‍රවණය කරන්න. එසේ ශ්‍රවණය කරන ගමන් ඔබත් මන්ත්‍රය සෙමින්ම මුමුණන්න. දින 21ක් මේ විදිහට කරනකොට ඔයා බලාපොරොත්තු වූ ආකාරයටම දවසින් දවස ඔහුගේ හෝ ඇයගේ සිදුවෙන වෙනස්වීම ඔයා පුදුම කරවනවා කියලා ඉරහඳ වගේ විශ්වාසයෙන් කියන්න පුළුවන්. ඒ වගේම අමතක නොකර මේ වගේ වටිනා වීඩියෝ හැමදාම ඔයාලට ගේන දේවකතා YouTube නාලිකාව සබ්ස්ක්‍රයිබ් කරලම මන්ත්‍රයට සමන් දීම ආරම්භ කරන්න. උතුම් කාමදෙවියන්ගේ ආශිර්වාදෙන් ඔබේ ආදර ගැටලුවට ඉක්මන් විසඳුමක් ලැබේවායි කියා අප හදවතින්ම ප්‍රාර්ථනා කරනවා. ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं
මන්මතායේ පුරුෂාමාර බීජම්ච සාධ්‍යම් පුරුෂවශ්‍යම් මන්මත මායාවිධානම් මහා විභූතායේ ස්වාහා. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं
මන්මතායේ පුරුෂාමාර භීජම්ච සාධ්‍යම් පුරුෂවශ්‍යම් මන්මත මායාවිධානම් මහා විභූතායේ ස්වාහා. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा. ॐ ह्रीं मन्मथायै पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूतायै स्वाहा.
ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार भीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा।
ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा। ॐ ह्रीं मन्मथाये पुरुषामार बीजं च साध्यं पुरुषवश्यं मन्मत मायाविधानं महाविभूताये स्वाहा।